उपदेष्टाय च नमो प्रभयाय च निवेष्टाय च नमः पादुं सत्याय च नरस्याय च नमः शोषाय च हरित्याय च नमो लोक्याय चोदव्याय च नमः ऊर्याय च सोम्याय च नमः पर्याय च पर्णसत्याय च नमो मधुरमाणाय चाभिघ्नते च नमः आखिरते च प्रखिरते च नमो भक्तिरिकेभ्यो देवानां नमो विक्षीणकेभ्यो नमो विचिह्नतेभ्यो नम आनिर्हतेभ्यो नम आनिर्भक्तेभ्यः द्रावे अन्नसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनाम् आभेमारोमो क्षयद्वीराय प्रभरामहे मतिम् यथा रश्मसत्त्रिपदे चतुष्पदे विशाल्य नमसा विधेमते गच्छक्षयोश्चमनुराय चेतिलातलश्यामदवरुद्रप्रणीतौ मानो महान्तमुदमानो अर्भकं मानौक्षन्तमुदमान उक्षितम् मानो बधे पितरं मोदमातरं प्रियामानस्तनुवो रुद्ररेषः मानस्तोकेतन हेमान आयुषिमानो कोशुमानो अश्वे सुरेशः वीरान् मानो रुद्रभावितो वधे भविष्मन्तो नमसा विधेमते आरान्ते भोग्न उत पूर्णे वस्तु रक्षा च नो बलि च देवभ्योऽभ्यदा च नः शर्म यच्छद्विरभाः स्तुरिश्रुतङ्गर्तसदयुवानं धृगर्ण भीममुपहत्नुमुग्रम् विराजकेन्द्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवन्तु सेनाः परिणो रुद्रस्य हेतिर्गृणक्तु परिद्वेषस्य दुर्मदिरकायोः अवस्विरामभगवद्भ्यस्तनुष्वमेव स्तोकाय तनयाय मृडया हेणुष्टमशिवतम शिवो नः सुमना भव परमे वृक्षते अस्तु भगवः यास्ते सहस्रकं हेतयोन्यमस्मन्निवन्तु ताः सहस्राणि सहस्रथा वा भुवोस्तव हेतयः तासामीशानो भगवः पराचीना दिवास्थितिकण्ठादिवरुद्रा उपस्थिताः ये वृक्षेषु सस्मिञ्जलालीलग्रीवानिरोहिताः ये भूतानामधिपतयो विशिखासक्कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पतिरक्षय ऐलहृदाय व्युधे दिव्ये शममन्नौ पादोपनिशमिशमस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोऽध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यन्विस्तो यश्च नो द्वेष्टितौ।